ॐ श्री आञ्जनेयाय नमः श्रीरामदूत आञ्जनेयस्तोत्रं रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळं रं रम रं रम रम, रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि कं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं कम कम कम् ख्गरूपम् त्रिभुवननिलयम् देवता सुप्रकाशम् कं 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 कल्पवृक्षम् मणिमयमकुटम् माय मायास्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि

अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चिस्त्वरूपम् सकलधिशयसं रामदूतम् नमामि सं साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षम् सत्यगीतं, सकलमुनिनुतं, शास्त्रसम्पत्करीयम् शं सं निपुनसुललितं, निपुनसुलितम् नित्यतत्त्वस्वरूपम् शं सं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखम् सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशसिनयनं रम्यगम्भीरभीमम् हं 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 हासं सुरवरनिलयम् ऊर्ध्वरोमं कराळम् हं हं हंस हंसम् सकलधिसयसन् रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि राम राम इति श्रीरामदूतस्तोत्रं सम्पूर्णम् ॐ श्री आञ्जनेयाय नमः ॐ श्रीरामचन्द्राय नमः स्वस्ति